श्री भगवान पांडुरंग परमात्मा श्री ज्ञानोदराय जगत गुरु तुकाराम महाराज शांति ब्रह्म एकनाथ महाराज श्री आदि गुरु शंकराचार्य तेषां सर्वेषां कृपया अस्माकं ब्रह्मसूत्रस्य विचारः प्रचलन् अस्ति। ब्रह्मसूत्रस्य विचारावसरे ब्रह्मसूत्रान्तर्गतस्य तृतीयाध्यायस्य तृतीयपादस्य पंचविंशति अधिकरणानाम् अस्माकं विचारः अभवत्। इदानीम् अग्रिमं विचारं पश्यामः। अत्र छान्दोग्योपनिषदन्तर्गतं तद्यद्भक्तं प्रथमम् आगच्छेत् तद्होमीयं स यां प्रथमम् आहुतिं जुयात् तां जुयात् प्राणाय स्वाहा इत्यादि मन्त्राः अस्य अधिकरणस्य विषयः वर्तते। तत्र सन्देहं पूर्वपक्षं च सिद्धान्तं च प्रदर्शयति। अधिकरणसारं त्रिपश्यन्तु। न लुप्यते प्राणाहुतिरभोजने न लुप्यते वा प्राणाहुतिरभोजने न लुप्यते तिथे पूर्वं भुञ्जीतेत्यादरोक्तितः उच्यते। प्राणाहुतिः अभोजने न लुप्यते वा यदि अभोजने यदि हम वयं भोजनं न करिष्यामः तदा भोजनं न क्रियते तदा प्राणाहुतेः लोपः भवति अथवा प्राणाहुतेः लोपः न भवति। तर्हि पूर्वपक्षः किं वदति? प्राणः न लुप्यते। कथम्? अतिथेः पूर्वं भुञ्जित इति आदरोक्तितः। अतिथेः पूर्वं भुञ्जित अतिथेः प्रागेव भोजनं कर्तव्यम् इति आदरोक्तेः प्राणाहुतिः न लुप्यते। सिद्धान्ते वदति भोज्यार्थान्नोपजीवित्वात् तल्लोपे लोपयिष्यते। भोज्यार्थान्नोपजीवित्वात् तल्लोपे लोपयिष्यते। भुक्तिपक्षे पूर्वभुक्ता वादरोऽप्युपपद्यते। भुज्यर्थात् न उपजीवित्वात् तल्लोपे लोपः इष्यते। भुज्यर्थान्नोपजीवित्वात् भुज्य अर्थात है ना अर्थान भुज धातु अर्थ यत् अन्नम तत्रैव उपजीवित्वात् मनुष्यस्य यदि जीवकम अन्नम उपजीवी पुरुषः तत्रैव अस्माकं प्राणाहुति अन्नोपरियव जीवति। अर्थात यदि भोजनं करिष्यामः तदा प्राणाहुति भवति। तस्मात् तल्लोपे कस्य लोपे प्राणाहुति
लोपे ते अन्न लोपे प्राणाहुतेः अपि लोपः भवति। भुक्ति पक्षे पूर्वभुक्तवादरो अपि उपपद्यते। भुक्ति पक्षे भोजन पक्षे पूर्व भुक्तौ आदरः अपि उपपद्यते। आदर पूर्व भुक्त माने प्रथम भोजने आदरस्य अपि सिद्धिः भवति। अधिकरणसारं ते भाष्यं छांदोग्ये वैश्वानर विद्यां प्रकृत्य श्रूयते। छांदोग्य उपनिषद वैश्वानर विद्यायाः प्रकरणम् उत्थाय श्रूयते वाक्यं किं तदीयद्भक्तं प्रथममागच्छेत् तद्होमीयं तत्र यद्भक्तं भक्तम् अर्थात् भातोदनं प्रथमम् आगमिष्यति तदा तद्होमीयं तदेव होमयोग्यम् अस्ति। स्वयं प्रथमाम् आहुतिं जुहुयात्। याम प्रथमाम् आहुतिं प्रथमाया आहुति तस्य प्रथमाया आहुते हवनं कुर्यात् तदा प्राणाय स्वः इत्यादि वदेत्। तर्हि तत्र पंच प्राणाहुतयो विहिताः। कति प्राणाहुतयः विहिताः? पंचार्थात् ठीक है ना? तासु च परस तद अग्निहोत्र शब्द प्रयोग। तासु प्राणाहुतेषु परः अग्नि अग्निहोत्र शब्द से प्रयोग कृतः। यह एतदेवं विद्वान अग्निहोत्रं जुहोति। यह एवं प्रकारेण विद्वान अग्निहोत्रस्य हवनं करोति। तत्र इदं विचार्यते। तत्र एतस्य विचारः क्रियते। किं क्रियते? किं भोजनलोपे लोपः प्राणाग्निहोत्रस्य उत अलोपः? यदि भोजनं न क्रियते भोजनस्य लोपः स्यात् तदा प्राणाहुतेः अपि लोपः भवति अथवा भोजनलोपे प्राणाग्निहोत्रस्य किम्? अच्छा, यथेह क्षुदिता बाला मातरं परिभासते एवं सर्वाणि भूतानि अग्निहोत्रम् उपासते। यथा क्षुदिता बालाः बुभुक्षिताः बालकाः मातरं परिभासते। मातुः परितः सर्वतः उपासनां कुर्वन्ति। तद्वत् सर्वाणि भूतानि अग्निहोत्रम् उपासते। अग्निहोत्रस्य उपासनां कुर्वन्ति। तत्र इदं विचार्यते। तत्र इत्थं विचारः क्रियते। किं भोजनलोपे लोपः प्राणाग्निहोत्रस्य उत अलोपः? भोजनलोपे प्राणाग्निहोत्रस्य लोपः भवति अथवा लोपः न भवति? भोजनस्य लोपे सति प्राणाग्निहोत्रस्य लोपः भवति अथवा लोपः न भवति इति संदेहः। तत्र सिद्धांती एव शंकां करोति। आदि प्रथमं सूत्रं पूर्वपक्षसूत्रं। तत्र सिद्धांती एव शंकां करोति। लिखितं टीकायां सिद्धांती शंकते तद्यद्भक्तमिति भक्तागमन संयोग श्रवणात् भक्तागमनस्य च भोजनार्थत्वात् भोजनलोपे लोपः प्राणाग्निहोत्रस्य इति।
तद्यद भक्तम तद्यद भक्तम अर्थात ओदनम इति भक्तागमन संयोग श्रवणात् भक्तस्य आगमनम तस्य च संयोगः एतस्य श्रवणात् भक्तागमनस्य भोजनार्थत्वात् भक्तस्य ओदनस्य आगमनं कस्य कृते अस्ति भोजनाय वर्तते अतः भोजनलोपे लोपः प्राणाग्निहोत्रस्य इति सिद्धान्ति सिद्धान्ते वदति भोजनलोपे सति प्राणाग्निहोत्रस्य अपि लोपः भवति एवं पूर्वपक्षे प्राप्ते न लुप्येत इति तावद् आह एतस्य लोपः न भवति इति आदौ वदन्ति कस्मात् लोपः न भवति इति आदरात् तथा हि वैश्वानर विद्यायाम् एव जाबालानां श्रुतिः वैश्वानर विद्यायाम् एव केषां श्रुतिः वर्तते जाबालानाम् एका श्रुतिः अस्ति किम् पूर्वोतिथिभ्यो स्नियात् अच्छा आदरादलोपः आदरादलोपः पूर्वपक्षी वदति भो महोदयः न आदरात् भोजनस्य आदरः क्रियते तस्मात् कारणात् अग्निहोत्रस्य आदरः क्रियते अतः अग्निहोत्रस्य लोपः न भवति तथा हि वैश्वानर विद्यायां जाबालानां श्रुतिः हे जाबाल शाखाध्यायिनः तत्र वैश्वानर विद्यायाम् एका श्रुति वर्तते का पूर्वोतिथिभ्यो स्नियात् अतिथिभ्यः पूर्वः सन् अस्नियात् अतिथिभ्यः अतिथिभ्यः पूर्वमेव भवन् भोजनं कुर्यात् यथा वै स्वयं अहुत्वा अग्निहोत्रं परस्य जुहुयात् यथा येन प्रकारेण स्वयं हवनं न कृत्वा अन्यस्य अग्निहोत्रं जुहुयात् तत् यतो इति श्रुतिः वर्तते अनया श्रुत्या यः अन्नस्वामी वर्तते सः आदौ भोजनं कुर्यात् पश्चात् अन्ये यथा यथा वै स्वयं अहुत्वा निन्दां कुर्वन्ति केचन किं कुर्वन्ति स्वयं हवनं न कुर्वन्ति स्वयं हवनम् अकृत्वा परस्य अग्निहोत्रं जुहुयात् अन्यस्य अग्निहोत्रं जुहुयात् स्वयं न कुर्यात् अन्यस्य अग्निहोत्रं कुर्यात् तदा को लाभः कः लाभः नास्ति तस्मात् एवं अर्थवादेन अतिथि भोजनस्य प्राथम्यं निन्दित्वा अतिथि भोजनस्य प्राथम्यस्य निन्दां कृत्वा स्वामिनः भोजनं प्रथमं प्रापयन्ति स्वामी अर्थात अन्नस्वामी तस्यैव भोजनम् आदौ भवेत् इति प्रापयन्ति श्रुति प्राणाग्निहोत्रे आदरं करोति प्राणाग्निहोत्रे किं करोति आदरं प्रदर्शयति अर्थात प्राणाग्निहोत्रं कुर्यात् या हि न प्राथम्य लोपं सहते या श्रुति प्राथम्य भोजनस्य प्रथम भोजनं स्य लोपमपि न सहते अर्थात आतिथि प्रथमं भोजनं कुर्यात् तदपि सा श्रुतिः न सहते
अतः नतराम सा प्राथम्यवतः अग्निहोत्रस्य लोपम सहते इति मन्यते। अतः प्राथम्यवतः अग्निहोत्रस्य निश्चित रूपेण लोपम न सहते इति अस्माभिः मन्यते। अर्थात श्रुति ही लोप अग्निहोत्रस्य लोपम न सहते। तथा सिद्धांति शंकते ननु भोजनार्थम भोजनार्थ भक्त गमन संयोगात भोजन लोपे लोप प्रापित। भोजनस्य कृते भक्तस्य आगमनस्य संयोग श्रवणात् यदि भोजनं न स्यात् तदा अग्निहोत्रमपि न स्यात्। भोजन लोपे लोपस्तु श्रुत्या प्रापितः तरी पूर्व पक्षी उत्तरम ददाति न। तस्य द्रव्य विशेष विधानार्थत्वात् भोजनार्थ भक्तागमन यत् श्रवणं वर्तते तत्तु द्रव्य विशेष तस्य विधानस्य कृते वर्तते अन्यस्य कृते नास्ति। अर्थात अग्निहोत्र लोप से बोधम कर्तुं न वर्तते। प्राकृते ही अग्निहोत्रे प्रवृत्तीनां द्रव्याणां नियतत्वात् यहाँ पे अग्निहोत्र शब्दात् कौंडपायिनाम् अयनवत् तद्धर्म प्राप्तौ सत्यां भक्त द्रव्ये कथा गुण विशेष विधानार्थमिदम् वाक्यं तद्यत् भक्तम् इति मुक्तम् प्राकृति ही अग्निहोत्र पय प्रवृत्तीनां द्रव्याणाम् अग्निहोत्रादि द्रव्याणाम् अग्निहोत्र पय अग्निहोत्रे प्राकृते अग्निहोत्रे अस्माकं यत् प्राकृतम् अग्निहोत्रम् अर्थात भोजनात्मकम् अग्निहोत्रम् तस्मिन् अग्निहोत्रे पय प्रवृत्तीनां द्रव्याणां नियतत्वात् पय इत्यादि द्रव्याणि नियतानि सन्ति। तेषां नियतत्वात् प्राकृत अर्थात लौकिक प्राकृत अर्थात लौकिक अग्निहोत्रे पय इत्यादि द्रव्याणि नियतानि सन्ति। तद्वत् यहापि अस्माकं भोजनात्मकं यत् अप्राकृतम् अग्निहोत्रं तत्रापि अग्निहोत्र शब्दात् अग्निहोत्र शब्दस्य श्रवणात् अग्निहोत्र शब्दस्य विद्यमानत्वात् कौंडपायिनाम् अयनवत् ये कौंडपायिनः सन्ति तेषाम् अयनं यथा तद्वत् तद्धर्म प्राप्तौ सत्यां इदानीं कौंडपायिनाम् अयनवत् एतत् दृष्टान्तः एतस्य दृष्टान्तस्य चर्चा द्रष्टव्या। आदौ भाष्यरत्न प्रभायां प्रथमा एव पंक्ति वर्तते यथा कुंडपायी सत्र गते मासाग्निहोत्रे किंचित कुंडपायिनाम् अयने मासम अग्निहोत्रम जुहोति इति वाक्यं वर्तते। अत्र नित्याग्निहोत्रे मासगुणो वा विधीयते न अग्निहोत्र
शब्दात नित्याग्निहोत्र वाचकात नित्याग्निहोत्र धर्माणाम पयोद्रव्यादीनां प्राप्ति अस्ति कुत्र कुंडपायिनां सत्रे यथा नित्य अग्निहोत्रे अस्ति तेषामेव धर्माणां कुंडपायिनां सत्रेऽप्ति प्राप्तिर्भवति तथा यापि अत्रापि प्राणाहुतिषु अग्निहोत्र शब्दवशात् कुत्र प्राणाहुति यत्र मुखे प्राणानाम् आहुतयः दीयन्ते तत्रापि पयोद्रव्यादीनाम् उत्सर्गतः प्राप्तौ पयः द्रव्य दूध इत्यादि द्रव्याणां दुग्धादि द्रव्याणाम् उत्सर्गतः सामान्यतः प्राप्ति भवति प्राप्तौ सत्यं भोजनार्थ भक्त द्रव्य विधान अपवादः कृतः भोजन के लिए भात रूपी द्रव्य के विधान का अपवाद किया अतः तस्मात् कारणात् भक्त विधे अपवादार्थत्वात् भक्त विधे अपवादस्य अपवादार्थत्वात् स भक्त विधि अपवादस्य कृते अस्ति तस्मात् भोजन लोपे भक्ताख्य भक्ताख्य गुणस्य अंगस्य लोपेपि भक्त नामक यह गुणः अंगम तस्य लोपे सत्यपि न मुख्यस्य अग्निहोत्रस्य लोपो भवति अपवादाभावे उत्सर्ग उत्सर्ग प्राप्त पया आदिना अपवादाभावे उत्सर्ग प्राप्त सामान्यतः प्राप्त पय इत्यादि द्वारा तस्य निष्पत्ति संभवात् कस्य तस्य माने अग्निहोत्रस्य निष्पत्ति संभवति इति प्राप्तम् इत्यर्थः तदा गुणलोपेन मुख्यस्य इति जैमिनी सूत्रम् गुणलोपे मुख्यस्य लोपः न भवति इति जैमिनी सूत्रमस्ति अर्थात आग्नेयाधाने सन्ति पौमानिष्टयः आग्नेयाधान में पौमानिष्टयः सन्ति तत्र अग्नये पौमानाय पुरोडाशमष्टाकपालं निर्वपेत अग्नि रूप पौमानस्य कृते अष्टाकपालं पुरोडाशं निर्वपेत अष्टाकपाल पुरोडाशस्य हवनं कुर्यात् इति निर्वापः श्रुतः एवं तत्र निर्वापः श्रूयते अर्थात हवनम निर्वपणम अर्थात निश्चित रीत्या हवनम श्रूयते तदंगत्वेन अग्निहोत्र हवन्याम हविंशी निर्वपेत तदंगत्वेन तस्य अंगत्वेन अग्निहोत्र हवन्याम हविंशी यानि हविंशी सन्ति तानि निर्वपेत तेषां हवनं कुर्यात् इति दर्श पूर्णमासाख्य प्रकृतौ विहिताग्निहोत्र वाक्यम विहिताग्निहोत्र हवन्यति देशेन प्राप्त विहिताग्निहोत्रे होत्र हवने आतिदेशन अर्थात प्रकृतिवद विकृति कर्तव्या इति अतिदेश वाक्येन हवनं प्राप्तं तदा किं वदन्ति आधान काले अग्निहोत्राभावात् तस्याः गुणभूताया लोपे भी मुख्य से निर्वापस्य न लोपः अग्निहोत्र से अभावात् आधान काले अग्निहोत्रं न स्यात् तदापि गुणभूताया
लोपे भी गुणभूतायाः तस्याः अर्थादर्श पूर्णमास प्रकृते है लोपे सत्य मुख्य से लोप न भवति तद्वत् अत्रापि देयम् लिखितम् भक्त द्रव्य कथा गुण भक्त द्रव्य एकता गुण विशेष विधानार्थम इदम वाक्यम तद्यद भक्तम बात रूपी द्रव्य के गुण विशेष को बताने के लिए तद्यद भक्तम यह वाक्य है। अतः गुणलोपे न मुख्यस्य इति एवं प्राप्तम गौणस्य लोपे सत्य मुख्यस्य लोपः न भवति इति गुणस्य भवति मुख्यस्य लोपः न भवति इति एवं प्राप्ते भोजन लोपे अपि अद्भिर्वा अन्येन वा यदि भोजनं न स्यात् तदा जलेन अन्येन केनचिदपि साधनेन अविरुद्धेन द्रव्येण प्रतिनिषेधान प्रतिनिषेध निधान न्यायेन प्राणाग्नि होत्रस्य अनुष्ठानम् इति अर्थात किति प्रतिनिधान न्यायेन अन्य प्रतिनिधानम् यदि भक्तं नास्ति चित्तस्य अन्य कश्चन प्रतिनिधि स्यात् तद्द्वारा वयम् अग्निहोत्रं कर्तुं शक्नुमः इति पूर्वपक्षे प्राप्ते सति सिद्धान्ति वदति। अतः सिद्धान्तिनः सिद्धान्ति उत्तरं वदति उपस्थितेतस्तद्वचनात् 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 नारायण उपस्थिते भोजने भोजनस्य उपस्थितौ जातायाम् अतः तस्मादेव भोजन द्रव्यात् तस्मात् यद् भोजनं द्रव्यं तस्मात् भोजन द्रव्यात् एव प्रथमोपनिपतितात् प्रथम प्राप्तात् भोजन द्रव्यात् प्राणाग्निहोत्रं निर्वर्तयितव्यम् प्राणाग्निहोत्रं संपादनीयम् है ना निर्वर्तयितव्यम् अर्थात प्राणाग्निहोत्रस्य संपादनं कर्तव्यम् कुर्यात् कस्मात् कस्मात् वदन्ति तर्हि उत्तरं ददाति तद्वचनात् तथैव कथनात् उपस्थिते एतत् लिखितम् उपस्थिते भोजने उपस्थिते अग्निहोत्रं भवति तद्वचनात् तथैव कथनात् भाष्यमपि भवति सूत्रमपि भवति तद्वचनात् तद्वचनात् अर्थात् तथा हि तद्यद्भक्तं प्रथममागच्छेत् तद्होमीयं तत्र यद्भक्तं ओदनात्मकं द्रव्यं प्रथमम् आगच्छेत् तदेव होमयोग्यमस्ति इति सिद्धवत् भक्तोपनिपात परामर्शेण सिद्धवत् सिद्ध इव भक्तस्य ओदनस्य उपनिपात प्राप्ते है उपनिपात अर्थात प्रकृत भक्तागमनम सिद्धवत् उपनिपात अर्थात प्रकृत भक्तस्य आगमनम आगमनस्य परामर्शेण परार्थ द्रव्य साधनतां प्राणाहुतीनां विधाति अन्य के द्रव्य की साध्यता प्राणाहुतियों में बताई जाती है प्राणाहुति में हवन किया जाता है ता अप्रयोजक लक्षणापन्ना सत्य
ताः अप्रयोजकलक्षणपन्नः भूत्वा कथं भोजनलोपे द्रव्यांतरं प्रतिनिधापयेयुः। है ना, भोजन लोपे सति द्रव्यांतरस्य प्रतिनिधि कथम कथम करिष्यतः यदि भोजन से वो लोप अभूत, ये तो ये अप्रयोजक लक्षणापन्ना सत्य ताः भोजन लोपे सन्ति कथम प्राणाहुतयः प्रतिनिधापयोः अन्य द्रव्यम प्रतिनिधि रूपेण स्वीकुर्युः। यतो हि यदा वयं भोजनं कुर्मः तदा प्रथम यद् भक्तम् आगच्छति तेनैव भोजनं कर्तव्यम्। तर्हि एते कथं प्रतिनिधिं स्वीकुर्युः। प्रतिनिधे स्वीकारः न भविष्यति, जलादिना हवनस्य विधानं न संभवति। यदुक्तम अग्निहोत्र शब्दात् द्रव्यांतर प्राप्ति, अग्निहोत्र शब्दात् अन्य द्रव्य से प्राप्ति संभवति इति यत्पूर्वपक्षिणा उक्तं तद्विषयकं तत्र सिद्धान्ति वदति न चात्र प्राकृत अग्निहोत्र धर्म प्राप्ति, अत्र प्राकृत अग्निहोत्र धर्मस्य प्राप्ति अस्मिन् या होमे न भवति। किमर्थं? कुंडपायिनाम अयनैः मासम अग्निहोत्रम जुहोति। कुंडपायिनाम अग्नि आयने एक मास पर्यन्तम अग्निहोत्रस्य हवनं कुर्वन्ति इति विधि उद्देश्यगतः अग्निहोत्र शब्दः विधि उद्देश्यगतः अग्निहोत्र शब्दः आसीत् तद्वद् भावं विधापयत्। तद्वत् भावस्य विधानं कुर्यात् इति युक्ता तद्धर्म प्राप्ति एवं तस्य धर्मस्य प्राप्ति योग्या अस्ति। यह पुनः अर्थवादगतो अग्निहोत्र शब्दो, अत्र पुनः अर्थवादे विद्यमानः अग्निहोत्र शब्दः न तद्वत् भावं विधापयितुम् अर्हति। है ना, यहाँ पर अर्थवाद में होने वाला अग्निहोत्र शब्द तद्वत् भाव तद्लौकिक अग्निवत् एतद् अग्निहोत्रम् अस्ति इति विधानं कर्तुं न शक्नोति। तद्धर्म प्राप्तौ लौकिक अग्निहोत्रस्य धर्मस्य प्राप्तौ सत्यां च अभ्युपगम्यमानायां लिखितं न स्वीकृत अभ्युपगम्यमानायां स्वीकृते सति अग्निउद्धरणादयोऽपि प्राप्तेरन् तत्र अग्निउद्धारण हिताग्निउत्थापय अन्यत्र संस्थापनम् इत्यादि अपि प्राप्ति भविष्यति न चास्ति संभवः। अब अत्र कथं क्रियते? मुखे हवनं क्रियते, यहाँ की अग्नि उधर लेके जाओ तो मुख से कहाँ निकली जाती? जीवा निकली जाती क्या? अग्निउद्धरणं तावत् होमाधिकरण भावाय न चायम अग्नो होमो भोजनार्थ का व्याघात प्रसंगात। अग्नि उद्धरणम, अग्नि उद्धरणम निष्कासनम कस्य करते अस्ति? होमाधिकरण भावाय, होमाधिकरण के सिद्धि के लिए, उसके अस्तित्व के लिए। न चायम अग्नो होम है भोजनार्थता व्याघात प्रसंगात। ये अग्नि में होम नहीं है, यदि हम बोलेंगे नहीं मुख्य हवनम क्रियते सब अग्न होम क्रियते, सिद्धांत कहते ना ना, भोजन से अर्थस्य हानि भविष्यति। यदि अग्न होम क्रियते तो भोजनार्थ हानि स्यात्। भोजनोपनियुक्त द्रव्य संबंधाच्च अस्य एव एष होम। भोजनोपनीत द्रव्य संबंधात, भोजन संबंधी द्रव्य से भोजन अथवा भोजनाय उपनीत द्रव्य से संबंधात आस्य एव एष होम। आस्य अर्थात मौखिकः, मुखे जायमानः अयं होमः वर्तते। तथा च
जाबालश्रुतिः किं वदति पूर्वो अतिथिभ्यो अश्नीयात् अतिथिभ्यः पूर्वमेव भोजनं कुर्यात् इति हास्यादारम्भेव इमां होमनिर्वृत्तिं दर्शयति मुखादारम्भेव होमस्य निष्पत्तिं ग्रन्थकारः दर्शयति अतएव च यः अपि सापादिकानि एव अग्निहोत्रांगानि दर्शयति सांपादिकानि इसलिए यहाँ पर संपादिक संपादन किए हुए ही अग्निहोत्रादियों के अंगों का दर्शन कराते, वास्तविक नहीं। संपादन किया ये यही है, देखो हो रहे वो लोभेदिर लोमाने बहिर्त्या बहिर हृदय गारपत्यो मनोहनार पचना हसमावनीय। इसलिए ही कहते कि ऊर ही वेदी है, लोम ही बरी है, हृदय है गारपत्य मनोहनार वचन है और मुख आवनीय अग्नि है। वेदी श्रुति ही छात्र वेदी की श्रुति यहाँ पर स्थंडित मात्रोपलक्षणार्थ केवल स्थंडितस्य उपलक्षणार्थ अस्ति इति द्रष्टव्यम्। मुख्य अग्निहोत्रे वेद्य भावात् मुख्य अग्निहोत्रे वेद्य विषयः नास्ति तदंगानां च यः संविपादेशितत्वात् अग्निहोत्रस्य अंगानाम् एव अत्र संपादनं कर्तुम् इष्टमस्ति। क्या मुख्य अग्निहोत्र में वेद्य का भाव मुख्य मुख में होने वाले अग्निहोत्र में विधि का अभाव होने से आपको विधि का ही बताए। और कहते हैं कि तस्मा भोजन कृतकालीन कृतकालीन भोजनेन एव संयोगात् भोजनेन सह एव सम्बन्धो वर्तते तस्मात् अग्निहोत्र कालावरोध संभवः अग्निहोत्रस्य कालस्य अवरोधः संभवति। एवं अन्येपि उपस्थानादयो धर्माः केचित् कथंचित् विद्यन्ते केचित् केचन कथंचित् केनचित् प्रकारेण विरुद्धाः भवन्ति। तस्मात् भोजन पक्षे एव एते मंत्र द्रव्य देवता संयोगात् भोजन पक्ष में ही भोजन पक्ष मध्ये इति मंत्र देवता संयोगात् पंचहोमा निर्वर्तयितव्या पंचहोमानां निष्पत्तिः कर्तव्या। यत् तु आदर दर्शन वचनम् आदरं दर्शयितुं वचनं वर्तते तद् भोजन पक्षे प्राथम्य विधानार्थं तद् भोजनस्य पक्षे प्राथम्यस्य विधानस्य कृते वर्तते। नयि अस्ति वचनस्य अतिभारः नास्ति न तो अनेन अस्य नित्यता शक्यते दर्शयितुं वचनेन एतस्य यज्ञस्य नित्यता अपि दर्शयितुं न शक्य। तस्मात् भोजनलोपे लोप एव प्राणाग्निहोत्रस्य भोजनलोपे सति प्राणाग्निहोत्रस्य लोपः एव भवति इति सिद्धान्तिनः यथातथ अलम्। ओम पूर्णमदः पूर्णमिदं